गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले देहि नहि रक्षति दुःखं कर्णे भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले देहि नहि रक्षति दुःखं कर्णे मूढजहि धनागम तृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां मूढजहि धनागम तृष्णां कुरु सद्बुद्धिं मनसि वितृष्णां यल्लभसे निज परमोपातं वित्तं तेन विनोदय चित्तं यल्लभसे निज परमोपातं वित्तं तेन विनोदय चित्तं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले देहि नहि रक्षति दुःखं कर्णे नारी स्तन भरनाभिदेशं दृष्ट्वा मादा मोहावेशं नारी स्तन भरनाभिदेशं दृष्ट्वा मादा मोहावेशं एतन्मासवशादिविकारं मनसि विचिन्तय वारं वारम् एतन्मासवशादिविकारं मनसि विचिन्तय वारं वारम् नलिनीदलगत जलमति तरलं तद्वज्जीवितमतिशयचपलं नलिनीदलगत जलमति तरलं तद्वज्जीवितमतिशयचपलं व्याधि अभिमानग्रस्तं लोकशोकहतं च समस्तं इति व्याधि अभिमानग्रस्तं लोकशोकहतं च समस्तं यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक्तः यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक्तः पश्चाज्जीवति जर्जरदेहे वार्तां कोऽपि न पृच्छति हे पश्चाज्जीवति जर्जरदेहे वार्तां कोऽपि न पृच्छति हे यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे यावत् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायो देहापाये भार्यां बिभ्यति तस्मिन् काये गतवति वायो देहापाये भार्यां बिभ्यति तस्मिन् काये बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परिब्रह्मणि कोऽपि नासक्तः वृद्धस्तावत् चिन्तासक्तः परिब्रह्मणि कोऽपि नासक्तः काते कान्ता कस्ते पुत्रा संसारोऽयं तीव विचित्रा काते कान्ता कस्ते पुत्रा संसारोऽयं तीव विचित्रा कस्य तं वा कुत आयातः त्वत्तं चिन्तय तदिह भ्राता कस्य तं वा कुत आयातः तत्त्वं चिन्तय तदिह भ्राता सत्संगते निस्संगत्वं निस्संगते निर्मोहत्वं सत्संगते निस्संगत्वं निस्संगते निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्ति निर्मोहत्वे निश्चलतत्वं निश्चलतत्वे जीवन्मुक्ति वयसि गते कः काम विकारः शुष्के नीरे कः कासारः वयसि गते कः काम विकारः शुष्के नीरे कः
का सारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः मा कुरु धन जन यौवन गर्वं हरति निमेषात् कालः सर्वं मा कुरु धन जन यौवन गर्वं हरति निमेषात् कालः सर्वं मायामयम् इदमखिलं हेत्वा ब्रह्मपदं त्वं प्रविश विदित्वा मायामयम् इदमखिलं हेत्वा ब्रह्मपदं त्वं प्रविश विदित्वा दुनियामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः दुनियामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चति आशावायुः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चति आशावायुः द्वादश मञ्जरिकाभिर्शेषः कथितौ वैयाकरणशेषः द्वादश मञ्जरिकाभिर्शेषः कथितौ वैयाकरणशेषः उपदेशो भूद्दिव्या निपुणे श्रीमच्छङ्कर भगवच्चरणैः उपदेशो भूद्दिव्या निपुणे श्रीमच्छङ्कर भगवच्चरणैः ताते कान्ताक् धनगत चिन्ता वातुल्यकिंतो नास्ति नियन्ता काते कान्ता धनगत चिन्ता वातुल्यकिंतो नास्ति नियन्ता त्रिजगति सर्जन संगतिरैका भवति भवानवतरणे नौका त्रिजगति सर्जन संगतिरैका भवति भवानवतरणे नौका जटिलो मुण्डीलुञ्चित केशः काषायाम्बर बहुकृतवेषः जटिलो मुण्डीलुञ्चित केशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः अङ्गं गलितं कलितं मुण्डं दशनविहीनं दतं तुण्डम् अङ्गं गलितं कलितं मुण्डं दशनविहीनं दतं तुण्डं वृद्धौ याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डं वृद्धौ याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डम् अग्रे वह्निः पृष्ठो भानुः रात्रौ चुबुकसमर्पितजानुः अग्रे वह्निः पृष्ठो भानुः रात्रौ चुबुकसमर्पितजानुः करतलभेक्षस तरुतलवासा तदपि न मुञ्चत्याशापाशा करतलभेक्षस तरुतलवासा तदपि न मुञ्चत्याशापाशः कुरुते गङ्गासागरगमनं व्रतपरिपालयमथवा दानं कुरुते गङ्गासागरगमनं व्रतपरिपालयमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं लभते जन्मशतेन ज्ञानविहीनः सर्वमतेन मुक्तिं लभते जन्मशतेन सुरमन्दिर तरुमूल निवासः शय्याभूतलमजिनं वासः सुरमन्दिर तरुमूल निवासः शय्याभूतलमजिनं वासः सर्वपरिग्रह भोगत्यागः कस्य सुखं न करोति विरागः सर्वपरिग्रह भोगत्यागः कस्य सुखं न करोति विरागः
योगरतो वा भोगरतो वा संगरतो वा संगविहीनः योगरतो वा भोगरतो वा संगरतो वा संगविहीनः यस्य ब्रह्मणि रमते चेतं नन्दति नन्दति नन्दत्येव यस्य ब्रह्मणि रमते चेतं नन्दति नन्दति नन्दत्येव भगवद्गीता किंचित गीता गंगाजललोकनिका पीता भगवद्गीता किंचित गीता गंगाजललोकनिका पीता सकृदपि येन मुरारिसमर्चा क्रियते येन मुरारिसमर्चा सकृदपि येन मुरारिसमर्चा क्रियते येन मुरारिसमर्चा पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे रथ्याचर पट विरचित कंथः पुण्या पुण्य विवर्जित पंथः रथ्याचर पट विरचित कंथः पुण्या पुण्य विवर्जित पंथः योगी योग नियोजित चित्तो रमते बालोन्मत्तव देव योगी योग नियोजित चित्तो रमते बालोन्मत्तव देव कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वं सारं विश्वं त्यक्त्वा स्वप्नविचारम् इति परिभावय सर्वं सारं विश्वं त्यक्त्वा स्वप्नविचारम् त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कोऽप्यसि मयि असहिष्णुः त्वयि मयि चान्यत्रैको विष्णुः व्यर्थं कोऽप्यसि मयि असहिष्णुः भवसंश्रितः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं भवसमुचितः सर्वत्र त्वं वाञ्छस्य चिराद्यदि विष्णुत्वं शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानं सर्वतोत्रज भेदाज्ञानं सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोत्रज भेदाज्ञानम् कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावयेकोऽहं कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावयेकोऽहम् आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढा आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढा गेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपं जस्रं गेयं गीता नाम सहस्रं ध्येयं श्रीपतिरूपं जस्रं ध्येयं सज्जनसङ्गे चित्तं ध्येयं दीनजनाय च वेत्तं ध्येयं सज्जनसङ्गे चित्तं ध्येयं दीनजनाय च वेत्तं सुखतः क्रियते रामा भोगः पश्चादन्तशरीरे रोगः सुखतः क्रियते रामा भोगः पश्चादन्तशरीरे रोगः यद्यपि लोके मरणं शरणं
तदपि न मुञ्चति पापाचरणम् यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यम् अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यं पुत्रादपि धनभाजां प्रीतिः सर्वत्रैसा विहिता रीतिः पुत्रादपि धनभाजां भीतिः सर्वत्रैसा विहिता रीतिः प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्य समेत समाधिविधानं पूर्ववधानं महदवधानं जाप्य समेत समाधिविधानं पूर्ववधानं महदवधानं गुरुचरणाम्बुज निर्भर भक्तः संसारादचिरात् भवमुक्तः गुरुचरणाम्बुज निर्भर भक्तः संसारादचिरात् भवमुक्तः सेन्द्रियमानसनियमादेवं यच्छसि निज हृदयस्थं देवं सेन्द्रियमानसनियमादेवं यच्छसि निज हृदयस्थं देवम् मूढः कश्चन वैयाकरणे डुम्प्रङ्करणाध्ययनधुरिणः मूढः कश्चन वैयाकरणे डुम्प्रङ्करणाध्ययनधुरिणः श्रीमच्छङ्कर भगवच्छिष्यै बोधित आशेच्छोदितकरणः श्रीमच्छङ्कर भगवच्छिष्यै बोधित आशेच्छोदितकरणः भज गोविन्दं गोविन्दं भज मूढमते नामस्मरणादन्य उपायं नहि पश्यामि भवति तरणे भज गोविन्दं भज मूढमते नामस्मरणाद् अन्यमुपायं नहि पश्यामि भवति तरणे भज गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति दुःखं करणे भज गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि रक्षति दुःखं करणे सम्प्राप्ते सन्निहिते काले नहि रक्षति दुःखं करणे तदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयामि।